श्रीगोपालकवचम् श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। शृणु देवि प्रवक्ष्यामि सावधानावधारय। नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतम् देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः। ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः। शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते। नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकम् नासिके मधुहा पातु चक्षुषी नन्दनन्दनः। जनार्दनः पातु दन्तान् धरं माधवस्तथा। ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः। हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा। हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु। कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः। लिङ्गं पातु गदापाणिर्बालक्रीडा मनोरमः। जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम्। उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः। आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः। वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः। ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः। शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः। शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः। भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो। गणनासु निशानाथो दिवानाथो दिनक्षये। इति ते कथितं दिव्यं कवचं परमाद्भुतं। यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः। तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः। अन्ते गोपालचरणं प्राप्नोति परमेश्वरी। त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः। अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं। सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। शृणु देवि प्रवक्ष्यामि सावधानावधारय। नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतम् देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः। ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः। शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते। नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकम् नासिके मधुहा पातु चक्षुषी नन्दनन्दनः। जनार्दनः पातु दन्तान् धरं माधवस्तथा। ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः। हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा। हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु। कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः। लिङ्गं पातु गदापाणिर्बालक्रीडा मनोरमः। जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम्।
उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो गणनासु निशानाथो दिवानाथो दिनक्षये इति ते कथितं दिव्यं कवचं परमाद्भुतं यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः अन्ते गोपालचरणं प्राप्नोति परमेश्वरी त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः शृणु देवि प्रवक्ष्यामि सावधानावधारय नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतं देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकं नासिके मधुहा पातु चक्षुषी नन्दनन्दनः जनार्दनः पातु दन्तान् धरं माधवस्तथा ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु कराङ्गुलीः श्रीधरो मे पादाङ्गुल्यः कृपामयः लिङ्गं पातु गदापाणिर्बालक्रीडामनोरमः जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम् उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो गणनासु निशानाथो दिवानाथो दिनक्षये इति ते कथितं दिव्यं कवचं परमाद्भुतं यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः अन्ते गोपालचरणं प्राप्नोति परमेश्वरी त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण
जीवन्मुक्तो भवेन्नरः। शृणु देवि प्रवक्ष्यामि सावधानावधारय। नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतम्। देवता बालकृष्णश्च चतुर्वर्गप्रदायकः। विनियोगः। ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः। शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते। नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकम्। नासिके मधुहा पातु चक्षुषी नन्दनन्दनः। जनार्दनः पातु दन्तान् धरं माधवस्तथा। ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः। हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा। हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु। कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः। लिङ्गं पातु गदापाणिर्बालक्रीडा मनोरमः। जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम्। उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः। आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः। वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः। ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः। शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः। शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः। भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो। गणनासु निशानाथो दिवानाथो दिनक्षये। इति ते कथितं दिव्यं कवचं परमाद्भुतं। यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः। तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः। अन्ते गोपालचरणं प्राप्नोति परमेश्वरी। त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः। अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं। सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः। यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। शृणु देवि प्रवक्ष्यामि सावधानावधारय। नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतम्। देवता बालकृष्णश्च चतुर्वर्गप्रदायकः। विनियोगः। ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः। शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते। नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकम्। नासिके मधुहा पातु चक्षुषी नन्दनन्दनः। जनार्दनः पातु दन्तान् धरं माधवस्तथा। ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः। हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा। हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु। कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः। लिङ्गं पातु गदापाणिर्बालक्रीडा मनोरमः। जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम्। उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः। आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः।
वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो गणनासु निशानाथो दिवानाथो दिनक्षये इति ते कथितं दिव्यं कवचं परमाद्भुतं यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः अन्ते गोपालचरणं प्राप्नोति परमेश्वरी त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः शृणु देवि प्रवक्ष्यामि सावधानावधारय नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतं देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुति नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकं नासिके मधुहा पातु चक्षुषी नन्दनन्दनः जनार्दनः पातु दन्तान् धरं माधवस्तथा ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः लिङ्गं पातु गदापाणिर्बालक्रीडा मनोरमः जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम् उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो गणनासु निशानाथो दिवानाथो दिनक्षये इति ते कथितं दिव्यं कवचं परमाद्भुतं यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः अन्ते गोपालचरणं प्राप्नोति परमेश्वरी त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः शृणु देवि प्रवक्ष्यामि सावधानावधारय नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतं
देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः। ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः। शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते। नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकं। नासिके मधुः पातु चक्षुषी नन्दनन्दनः। जनार्दनः पातु दन्तान् धरं माधवस्तथा। ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः। हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा। हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु। कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः। लिङ्गं पातु गदापाणिर्बालक्रीडामनोरमः। जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम्। उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः। आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः। वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः। ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः। शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः। शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः। भोजने केशिः पातु कृष्णः सर्वाङ्गसन्धिषो। गणनासु निशानाथो दिवानाथो दिनक्षये। इति ते कथितं दिव्यं कवचं परमाद्भुतं। यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः। तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः। अन्ते गोपालचरणं प्राप्नोति परमेश्वरी। त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः। अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं। सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः। यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। शृणु देवि प्रवक्ष्यामि सावधानावधारय। नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतं। देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः। ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः। शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते। नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकं। नासिके मधुः पातु चक्षुषी नन्दनन्दनः। जनार्दनः पातु दन्तान् धरं माधवस्तथा। ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः। हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा। हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु। कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः। लिङ्गं पातु गदापाणिर्बालक्रीडामनोरमः। जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम्। उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः। आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः। वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः। ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः। शयानं पातु पूतात्मा
गतौ पातु श्रियः पतिः शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो गणनासु निशानाथो दिवानाथो दिनक्षये इति ते कथितं दिव्यं कवचं परमाद्भुतं यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः अन्ते गोपालचरणं प्राप्नोति परमेश्वरी त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः शृणु देवि प्रवक्ष्यामि सावधानावधारय नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतं देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुति नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकं नासिके मधुहा पातु चक्षुषी नन्दनन्दनः जनार्दनः पातु दन्तान् धरं माधवस्तथा ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः लिङ्गं पातु गदापाणिर्बालक्रीडामनोरमः जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम् उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो गणनासु निशानाथो दिवानाथो दिनक्षये इति ते कथितं दिव्यं कवचं परमाद्भुतं यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः अन्ते गोपालचरणं प्राप्नोति परमेश्वरी त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः शृणु देवि प्रवक्ष्यामि सावधानावधारय नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतं देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः
अनुष्टुप् छन्दः श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकं नासिके मधुहा पातु चक्षुषी नन्दनन्दनः जनार्दनः पातु दन्तान् धरं माधवस्तथा ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः लिङ्गं पातु गदापाणिर्बालक्रीडा मनोरमः जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम् उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो गणनासु निशानाथो दिवानाथो दिनक्षये इति ते कथितं दिव्यं कवचं परमाद्भुतं यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः अन्ते गोपालचरणं प्राप्नोति परमेश्वरी त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीमहादेव उवाच अथ वक्ष्यामि कवचं गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। शृणु देवि प्रवक्ष्यामि सावधानावधारय। नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुदाहृतं देवता बालकृष्णश्च चतुर्वर्गप्रदायकः विनियोगः। ॐ अस्य श्रीगोपालकवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्रीबालकृष्णो देवता धर्मार्थकाममोक्षार्थे जपे विनियोगः। शिरो मे बालकृष्णश्च पातु नित्यं मम श्रुते नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकं नासिके मधुहा पातु चक्षुषी नन्दनन्दनः जनार्दनः पातु दन्तान् धरं माधवस्तथा ऊर्ध्वोष्ठं पातु वाराहश्चिबुकं केशिसूदनः हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु कराङ्गुलिः श्रीधरो मे पादाङ्गुल्यः कृपामयः लिङ्गं पातु गदापाणिर्बालक्रीडा मनोरमः जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम् उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः आग्नेय्यां पातु गोविन्दो नैऋत्यां पातु केशवः वायव्यां पातु दैत्यारी रैशान्यां गोपनन्दनः ऊर्ध्वं पातु प्रलम्बारी रथः कैटभमर्दनः शयानं पातु पूतात्मा गतौ पातु श्रियः पतिः शेषः पातु निरालम्बे जाग्रद्भावे यः पाम्पतिः भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषो
गणनासु निशानाथो दिवानाथो दिनक्षये इति ते कथितं दिव्यं कवचं परमाद्भुतं यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः अन्ते गोपालचरणं प्राप्नोति परमेश्वरी त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपाति चतुर्भुजः अज्ञात्वा कवचं देवी गोपालं पूजयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकं सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। श्रीनारदपञ्चरात्रे ज्ञानामृतसारे चतुर्थरात्रे श्रीगोपालकवचं श्रीगोपालार्पणमस्तु। ॐ श्रीगोपालाय नमः।